श्री गणेशाय नमः। श्री अंगारक स्तोत्रम्। अंगारक शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत रोगनाशनः विद्युत् प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम् अंगारक शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत रोगनाशनः विद्युत् प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम् अंगारक शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृत रोगनाशनः विद्युत् प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य
मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम् अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम् अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम् अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः
योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः
योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृकृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृकृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृकृता ध्रुवम्। अंगारकशक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृतरोगनाशनः विद्युत्प्रभो वर्णकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः।
योर्चयेदहनि भौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य कृता ध्रुवम्।